गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरो परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरौ श्रुतिस्मृतिपुराणानामालयम् करुणालयम् नमामि भगवत्पादशङ्करं लोकशङ्करम् भक्तहृत्तापनाशनम् भवभीतिहरन् देवम् भावये सततं हृदि विद्या विद्याविनयसम्पन्नौ वीतरागौ विवेकिनम् वन्दे वेदान्ततत्त्वज्ञौ विधुशेखरभारतीम् अनन्तगुणसम्पन्नामनन्ताभिधया श्रुताम् अनन्तज्ञानदा ी मातरं मातरम् प्रणुमो वयम् गैर्वाण्यासौ विबोधेन जीवनम् मौल्यसंयुतम् शारदामूर्तरूपिणी Thank <laughs> श्रीरामभुजङ्गप्रयातस्तोत्रम् विशुद्धं परं सच्चिदानन्दरूपं गुणाधारमाधारहीनौ वरेण्यम् महान्तम् विभान्तम् गुहान्तम् गुणान्तम् सुखान्तम् स्वयम् धाम रामम् प्रपद्ये शिवम् नित्यमेकं विभुन्तारकाख्यम् सुखाकारमाकारशून्यम् सुमान्यम् महेशम् कलेशं सुरेशं परेशं नरेशं निरीशं महीशं प्रपद्ये यदा वर्णयत्कर्णमूलेऽन्तकाले शिवो राम रामेति रामेति काश्याम् तदेकम् परन्तारकब्रह्मरूपम् भजेऽहम् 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 भजे

क्वणद्रत्नमञ्जीरपारविन्दल्लसन्मेखनाचारुपीताम्बराढ्यम् <Sýmá> महारत्नहारोल्लसत्कौस्तुभाङ्गन्नदच्छञ्जरी

पुरः प्राञ्जलीनाञ्जनेयादिभक्तान् मुद्रया भद्रया बोधयन्तम् भजेऽहं भजेऽहं भजे सदा रामचन्द्रम् त्वदन्यन्न मन्ये न मन्ये न मन्ये यदा मत्समीपम् समेत्य प्रचण्डप्रकोपैर्भटैर्भीषयेन्माम् तदा विष्करोषि त्वदीयम् स्वरूपम् सकोदण्डबाणम् निजे मानसे मन्दिरे सन्निधेहि प्रसीद प्रसीद प्रभो रामचन्द्र स सौमित्रिणा कैकैनन्दनेन स्वशक्त्यानुभक्त्या च संसेव्यमान स्वभक्ताग्रगण्यैः शारी नमस्ते नमोऽस्तीश राम प्रसीद प्रशाधि प्रशाधि प्रकाशम् प्रभो त्वमेवासी दैवं परं मे सुचैतन्यमेतत्त्वदन्यं सुचैतन्यमेतत्त्वदन्यन्न मन्ये यतो भूरमेयं वियद्वायुते जोजलोर्व्यादिकार्यञ्चरञ्चाचरन् च नमः सच्चिदानन्दरूपाय तस्मै नमो देवदेवाय रामाय तुभ्यम् नमो तुभ्यं नमः पुण्डरीकायताक्षाय तुभ्यं नमो भक्तियुक्तानुरक्ताय तुभ्यं नमः पुण्यपुञ्जै कलभ्याय तुभ्यं नमो वेदविद्याय वे चाद्याय पुंसे नमः सुन्दरायेन्दिरावल्लभाय नमो विश्वकर्त्रे नमो विश्वहर्त्रे नमो विश्वभोक्त्रे नमो विश्वमात्रे नमो विश्वनेत्रे नमो विश्वजेत्रे नमो विश्वपित्रे नमो विश्वमात्रे नमस्ते नमस्ते समस्तप्रपञ्चप्रभोगप्रयोगप्रमाणप्रवीण मदीयं मनस्त्वत्पदद्वन्द्वसेवां विधातुं प्रवृत्तं सुचैतन्यसिद्ध्यै शिवापि त्वदङ्घ्रिक्षमासङ्गिरेणुप्रसादाद्धि राम नरस्त्वत्पदद्वन्द्वसेवाविधानात् सुचैतन्यमेतीति किञ्चित्रमत्र पवित्रम् चरित्रम् नराये स्मरन्त्यं वहं रामचन्द्र भवन्तं भवान्तम् भरन्तम् भजन्तो लभन्ते कृतान्तम् न पश्यन्त्यतोन्ते स पुण्यः स गण्यः शरण्यो ममायन्नरो वेदयो देवचूडामणि सदाकारमेकञ्चिदानन्दरूपम् परं धाम राम प्रचण्डप्रतापप्रभावाभिभूतप्रभूतारिवीरप्रभो रामचन्द्र कथं वर्ण्यते वर्ण्यतेऽतीव बाल्ये यतो चण्डीशको दण्डदण्डम् दशग्रीवमुग्रं स पुत्रम् समित्रम् स रिद्दुर्गमध्यस्थ गणेशम् भवन्तम् विना रामवीरो नरो वासुरो वामरो वाजयेत्कस्त्रिलोक्याम् सदा राम रामेति रामामृतन्ते सदा पिबन्त नमन्तम् सुदन्तम् हसन्तम् हनुमन्तमन्तर्भजे तन्नितान्तम् सदा रामरामेति रामामृतन्ते सदा राममानन्दनिष्यन्दकन्दम् पिबन्नन्वहन्नन्वहन्नैव मृत् योऽर्बिभेमि प्रसादादसादात्तवैव असीतासमेतैरकोदण्डभूषैरसौमित्रिवन्द्यैरचण्डप्रतापैरलङ्केशकालैरसुग्रीवमित्रैररामाभिधेयैरलम् दैवतैर्नः अवीरासनस्थैरचिन्मुद्रिकाढ्यैरभक्ताञ्जनेयादितत्त्वप्रकाशैरमन्दारमूलैरमन्दारमालैररामाभिधेयैरलन्दैव तैर्नः असिन्धुप्रकोपैरवन्ध्यप्रतापैरबन्धु प्रयाणैरमन्दस्मिताढ्यैरदण्ड प्रवासैरखण्डप्रबोधैररामाभिधेयैरलन्दैव तैर्नः हरे रामसीतापते रावणारे खरारे मुरारे सुरारे परेति लपन्तन्नयन्तं नयन्तम् सदा कालमेवं समालोकया शेषबन्धो नमस्ते सुमित्रा सुपुत्राभिवन्द्य नमस्ते सदा कैकैनन्दनेड्य नमस्ते सदा वानराधीशवन्द्य नमस्ते नमस्ते सदा प्रसिद्ध प्रसीद प्रचंड प्रताप प्रसिद्ध प्रसीद प्रचंड प्रसीद प्रसीद प्रपन्नानुकंपिन कंपीन प्रसीद प्रसीद प्रभो रामचंद्र भुजङ्कप्रयातम् परं वेदसारं मुदा रामचन्द्रस्य भक्त्या च नित्यम् पठन् सन्ततन् चिन्तयन् स्वान्तरङ्गे स एव स्वयम् रामचन्द्रस्स धन्यः स एव स्वयम् रामचन्द्रः स धन्यः